नियतिकृत नियम रहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। गतदिने धर्मस्य लोपे उपमानस्य च लोपे याः लुप्तोपमाः भवन्ति तेषां विषये विचारः कृतः। अद्य लुप्तोपमायाः अन्येपि ये भेदाः संभवन्ति तद्विषये विचार्यते। काव्यप्रकाशे अग्रिमा पंक्तिः वर्तते। वादेर्लोपे समासे सा कर्माधार क्यचि क्यङि कर्मकर्त्रोर नमूली लुप्तोपमा भवति। वादेः व आदिः यस्य तस्य वादेः। अत्र वा शब्दः वर्तते। वा शब्दः अपि उपमावाचकः भवति। उपमायां विकल्पे वा अमरकोशे वा शब्दस्य अर्थः विकल्पः अपि उपमापि प्रतिपादितः। वा रूपे निपाते उपमा द्योतकत्वं वर्तते। इवादयः निपाताः द्योतकाः सन्ति। अतः द्योतकत्व पक्षः अपि आलंकारिकैः स्वीक्रियते। वस्तुतः ध्वनिवादिनः वैयाकरणमतानुसारिणः अतः द्योतकत्व पक्षः एव सिद्धांत इति प्रतीयते। तर्हि वादेः वा इव तुल्य सदृश इत्यादीनाम् उपमा प्रतिपादकानां लोपे सति अप्रयोगे सति वाचक लुप्ता उपमा स्वीक्रियते। वाचक लुप्ता ऐसा उच्यते। तर्हि प्रश्नः भवति यदि इवादीनां द्योतकत्वं तर्हि द्योतक लुप्ता इति वक्तव्यम् आसीत्, किन्तु तत्र प्रसिद्धिः वर्तते वाचक लुप्ता। इवादीनाम् उपमादि द्योतकत्वस्य वाचकत्ववत् नियतत्वेन तत्र वाचक शब्द प्रयोगः विधीयते। वा शब्दः उपमा द्योतकः इति वादेः उपमा प्रतिपादकस्य लोपे षट् लुप्तोपमाः भवन्ति। कथम? षट्
लुप्तोपमाः भवन्ति इति उच्यते। समासे समासगता वाचक लुप्ता। एवं क्यच प्रत्ययगता वाचक लुप्ता। व्याकरणे क्यच प्रत्ययः विधीयते। उपमानवाचकं पदं यदि कर्मणः बोधकं भवति तदा क्यच प्रत्ययः भवति। सूत्रम अस्ति उपमानात् आचारे। कर्मवाचकात् कर्मबोधकात् उपमानात् क्यच प्रत्ययः आचार रूपे अर्थे भवति। उपमानादाचारे इति सूत्रेण। पुनः क्यच प्रत्ययः आधारबोधकादपि उपमानवाचकात् शब्दात् भवति। तत्र कर्मणः उपमानात् उपमानादाचारे इति सूत्रेण भवति। अधिकरणबोधकात् उपमानात् अधिकरणात् चेति वक्तव्यम् इति वार्तिकेन भवति। एवं कर्म रूपम उपपदम उपमानम भवति। समीपस्थ प्रयुक्तम पदम भवति। तर्हि क्यच प्रत्ययः विधीयते। तो कर्म क्यजगता लुप्तोपमा। कर्म क्यजगता लुप्तोपमा आधार क्यजगता लुप्तोपमा। इति क्यचि द्विधा वाचक लुप्ता भवति। समासे तु एका पूर्वम उक्ता एव। एवं त्रिधा भवति। क्यङि च उपमा भवति। कर्तुः क्यं सलोपश्च इति सूत्रेण उपमानबोधकात् कर्तृपदात् उपमानभूतात् कर्तुः क्यं प्रत्ययः कर्तरी भवति। तो क्यं प्रत्ययः आचार रूपे अर्थे अयमपि भवति। तर्हि क्यंगता वाचक लुप्ता भवति। एवं णमुल प्रत्ययः अपि भवति धातोः यदा उपमानवाचकं पदम उपपदम भवति। वस्तुतः नमुली उपपद संज्ञा संभवति उपमाने कर्मणि च इति सूत्रेण। अत्र चकारात् कर्तायपि गृह्यते। तर्हि कर्तृरूपम उपमानम
कर्म रूपम वा उपमानम यदि उपपदम भवति तर्हि धातोः णमुल प्रत्ययः भवति। एवं कर्मोपमानोपपदक णमुलगता कर्तृपमानोपपदक णमुलगता च द्विधा वाचकलुप्ता भवति। एवं वाचकलुप्ता सोढ़ा भवति। षड्भेदाः भवन्ति अस्याः समासगता वाचकलुप्ता, कर्म क्यजगता वाचकलुप्ता, आधार क्यजगता वाचकलुप्ता, क्यंगता वाचकलुप्ता एवं कर्मोपपदक नमुलगता, कर्तृपपदक नमुलगता वाचक लुप्ता। एतदेव उच्यते वा शब्दः उपमाद्योतकः वर्तते तस्य वादेः उपमा प्रतिपादकस्य लोपे सट समासेन कर्मणः अधिकरणाच्च उत्पन्नेन क्यचा कर्तुः क्यंगा कर्तृबोधकात् उपमानवाचकात् पदात् क्यंगा कर्मकर्त्रोः उपपदयोः नमुला च भवेत्। एवं वाचकलुप्तायाः षड्भेदाः। तत्र समासगतायाः उदाहरणं दीयते। ततः कुमुदनाथेन कामिनी गंड पांडुना नेत्रानंदेन चंद्रेण माहेन्द्री दिक् अलंकृता। इदं पद्यं महाभारते द्रोणपर्वणि वर्तते। तत्र रात्रियुद्धं यदा प्रारब्धं तदा चंद्रोदयः भवति। चंद्रोदयस्य वर्णनम् इह अस्ति। अलंकृता विभूषिता। का विभूषिता? दिक् विभूषिता। दिक् दिशा, आशा, काष्ठा। तद्दिक् विभूषिता। का दिक्? माहेन्द्री। महेन्द्रः वर्तते अर्थात देवराजः। इंद्रः वर्तते देवता। यस्याः सा माहेन्द्री। महेन्द्र शब्दात् देवतार्थे अण प्रत्ययः भवति। अणः अनन्तत्वात् ङीप् प्रत्ययः। तर्हि माहेन्द्री महेंद्र देवता का दिक् अलंकृता अथवा महेंद्र स्वामी का महेंद्र स्वामी का महेंद्रः वर्तते इंद्रः स्वामी पालकः दिक्पालः यस्याः सा अर्थात पूर्व दिशा पूर्वस्याः दिशः पालकः इंद्रः। तो पूर्व दिशा अलंकृता। केन अलंकृता? चंद्रेण अलंकृता। कीदृशेन चंद्रेण? तो नेत्रानंदेन। नेत्रयोः आनंदः। यद्यपि चंद्रः
आनंदजनकः। अतः वक्तव्यम् आसीत् नेत्रानंदकेन अथवा नेत्रानंदजनकेन, किन्तु अत्र आनन्दरूपस्य
क्यच प्रत्ययः जातः क्यचि च इति त्वं भवति। व्याकरण प्रक्रिया तु अन्या वर्तते। सुतीयति इति पदे सुत इति पदं द्वितीयान्तम् एव वर्तते इत्यस्य निर्णयः पौरम इति उपमेयबोधकं यद् द्वितीयान्तं पदं वर्तते तद्वशात् भवति निर्णयः यदत्र द्वितीयान्तं वर्तते। अत्र पौरजनाः पुरे भवः पौरः राज्ञः पुरे जः जनः तिष्ठति तं पौरं जनं सुतीयति। तो अत्र पौरः जनः यः वर्तते स अस्ति उपमेयः। तस्य तुलना तस्य अत्र सादृश्यं सुतेन सह विधीयते। अत्र पौरजन इति पदम् उपमायाः उपमेयस्य बोधकम् अस्ति। सुत इति सुतमिति उपमानस्य बोधकं वर्तते। क्यच प्रत्ययः यः वर्तते स क्यच प्रत्ययः अत्र आचार रूपस्य धर्मस्य बोधकः वर्तते। अत्र आचारः वर्तते। यद्यपि क्यच प्रत्ययः आचार सामान्ये विधीयते किंतु सुतीयति सुतम इत्यादि पद विशेषस्य संबंधेन आचार विशेषे पर्यवस्यति आचार विशेषं बोधयति। अत्र राज्ञः पौरजनैः सह स आचारः कीदृशः वर्तते स्नेहेन पालनादि रूपः। यथा पिता स्नेहेन सुतं पालयति तथैव अयमपि राजा पौरं जनं स्नेहेन पालयति। क्यच प्रत्ययः अत्र साधारण धर्मस्य आचारस्य बोधकः। आचारः स सामान्य रूपः यद्यपि वर्तते तर्हि सामान्ये सर्वेषां विशेषाणाम् अंतर्भावः स सुतम् इति पद संबंधेन व्यक्तः अत्र भवति। तर्हि अत्र कर्मजत वर्तते सुतम् इति उपमानं तस्मात् क्यच प्रत्ययः अस्ति। अतः अत्र एका वर्तते वाचक लुप्ता। तो असौ राजा पौरम जनम सुतीयति। अग्रे कथयति असौ राजा समरांतरे समर मध्ये अंतः पुरीयति। अंतः पुरे इव आचरति इति विग्रहः भविष्यति। समरांतरे इति उपमेयवाचकं पदं वर्तते। अंतःपुरम् उपमानवाचकम् अस्ति। समरांतरे इत्यत्र सप्तमी वर्तते।
अतः तदुपमानवाचकं यत् अंतःपुरपदम तत्रापि सप्तमी एव भवति। उपमानोपमेयोः हि ईवादि प्रयोगे समान विभक्तिकत्वं भवति। अतः अर्थः भवति समरांतरे असौ राजा समर मध्ये अंतःपुरे इव आचरति। अतः अत्रापि क्यच प्रत्ययः आचार रूपम अर्थम बोधयति। अंतःपुरे अंतःपुरम उच्यते राज्ञीनां निवास भवनम यत्र राज्ञः निवसन्ति तत्र राजा स्त्रीणां मध्ये यथा विहारं करोति तथैव समर मध्येपि विहारं करोति। तो आनंदेन संचारः अंतःपुरे यथा आनंदेन संचरति तथैव अयं राजा समरेपि चरति। तो आनंदेन संचार रूपः सानंद संचार रूपः यह वर्तते अत्र साधारण धर्मः असौ धर्मः क्यच प्रत्ययेन बोध्यः वर्तते। अतः साधारण धर्मस्य बोधकः वर्तते क्यच प्रत्ययः। समरांतरे इति उपमेय बोधकम वर्तते अंतःपुरमिति उपमान बोधकम अस्ति। अतः अत्र अधिकरण विहित क्यच गता वाचक लुप्ता वर्तते। पूर्वम कर्म क्यच गता लुप्तोपमा अस्ति। राजकर्तृकः प्रजाजन कर्मकः यः आचारः वर्तते असौ आचारः सुतकर्मकाचारा भिन्नः वर्तते इति बोधः भवति। एवं अंतःपुराधिकरणकः यः सुख संचार रूपः आचारः तद भिन्नः एव सुख समरांतराधिकरणकः आचारः। अर्थात राजा सुखेन अंतःपुरे इव समरांतरे भ्रमति स राजा कीदृशः वर्तते तर्हि विचित्र चरित्र चुंचुः विचित्रैः चरित्रैः स चुंचुः वर्तते प्रसिद्धः वित्तः वर्तते तेन वित्तः चुंचुः चणपौ इति। एवं पूर्वार्धे उपमा वर्तते क्यच प्रत्ययगता। उत्तरार्धे कथयति कृपाणपाणेः यस्य कृपाणः वर्तते खड्गः पाणौ यस्य तस्य राज्ञः चरितानि यानि सन्ति ये आचाराः सन्ति तानि चरितानि अवलोक्य पराक्रमान् अवलोक्य सपत्नसेना नारीयते। समरसिम्नि समरे युद्धे सपत्नसेना नारीयते। अत्र सपत्न शब्दः शत्रुपरः। तो सपत्नानां सेना या अस्ति सा नारी इव
आचरति। तो नारी इव आचरति इति नारीयते। नारी इति कर्तृभूतम उपमानं वर्तते। तद्वाचकात् नारीपदात् अत्र कर्तुः क्यं सलोपश्च। तो क्यं प्रत्ययः यत्र कृतः, सलोपस्तु यत्र सकारान्तः शब्दः भवति तत्र सकारस्य लोपः भवति इति अन्या व्याकरण संबंधिनी प्रक्रिया। तर्हि अत्र सपत्नसेना समरसिम्नी नारीयते। शत्रुसेना वर्तते सा उपमेयभूता वर्तते। उपमेयस्य बोधकः शब्दः अस्ति सपत्नसेना। नारी शब्दः अत्र उपमानवाचकः वर्तते। क्यंग प्रत्ययः यत्र आचारे विहितः, अतः आचार रूपः यः अर्थः वर्तते। तो अत्र नारी इति पदस्य समभिव्याहारेण अर्थात संबंधेन क्यच प्रत्ययः क्यच प्रत्ययेन बोध्यः आचार विशेषः अस्ति। स आचार्य विशेषः वर्तते कातर्यादि भीरुतादि। यथा कातर्यादयः नारीषु भवन्ति तथैव सपत्नसेनायां वर्तते। तर्हि अत्र एवं बोधः अत्र जायते यत् नारी कर्तृकः यः वर्तते आचारः, भित्त्यादि रूपः यः आचारः, तद्भिन्नः आचारः वर्तते सपत्नसेना कर्तृकः। एवं अत्र कर्तुः उपमानात् विहितः यः क्यं तद्गता उपमा वर्तते। एवं अत्र तीसरः लुप्तोपमाः उदाहृताः। पूर्वार्धे अधिकरण विहित क्यचगता एवं च कर्म विहित क्यजगता लुप्तोपमा वाचक लुप्तोपमा। उत्तरार्धे तु क्यंगता कर्तृविहित क्यंगता वर्तते वाचक लुप्तोपमा। अग्रे नबुल प्रत्ययगताया वर्तते लुप्तोपमा सा उच्यते। मृधे निदाघ घर्मांशु दर्शम पश्यन्ति तं परे स पुनः पार्थ संचारम संचरत्यवनीपतिः। अत्र परे पर शब्दः अत्र शत्रूणां बोधकः। अतः परे शत्रवः तं राजानं पश्यन्ति। कीदृशं राजानं पश्यन्ति? तो निदाघ घर्मांशु दर्शम। निदाघस्य ग्रीष्मस्य यः घर्मांशुः भवति। घर्माः उष्णाः भवन्ति, अंशवः किरणाः
यस्य स घर्मांशुः सूर्यः उच्यते। तो निदाघस्य जः सूर्यः वर्तते तत्र निदाघ घर्मांशुम इव तम पश्यन्ति। शत्रवः तम राजानं निदाघ घर्मांशुम इव। निदाघस्य ग्रीष्मस्य प्रचंडम सूर्यम इव पश्यन्ति। अरे अयम ग्रीष्मकालिकः प्रचंडः सूर्यः कुतः अवतीर्णः कुत्र तो मृधे। मृध शब्दस्य अर्थः युद्धम। तो परे मृधे निदाघ घर्मांशु दर्शम पश्यन्ति तम। अत्र निदाघ घर्मांशुम इव इति तु वर्तते। लौकिकः विग्रहः अत्र नमुल प्रत्ययः अत्र विधीयते। तत्र नमुल प्रत्यये कृते दृश धातोः उपमानवाचक कर्मभूतोपमानवाचकम निदाघ घर्मांशुम इति पदम वर्तते। तस्मात् तस्मिन् उपपदे सति कर्मवाचके निदाघ घर्मांशु रूपे उपमाने उपपदे सति दृश धातोः अत्र नमुल प्रत्ययः नमुल इत्यत्र अम इति शेषः भवति। पुनः दृश इत्यत्र ऋकारस्य गुणः भवति। तर्हि निदाघ घर्मांशु दर्शम इति रूपम सिद्ध्यति। अत्र नियमः वर्तते कसादिषु यथा विध्यनुप्रयोगः कि नमुल प्रत्ययस्य प्रकृतिभूतः यः धातुः भवति स एव धातुः पश्चादपि प्रयुज्यते। अतः अत्र उपमा वर्तते। निदाघ घर्मांशुः उपमानम् अस्ति। दर्शन क्रिया या वर्तते दृश धातुना उपस्थाप्या या दर्शन क्रिया वर्तते। दर्शन क्रिया कर्मत्वम यत् वर्तते स साधारणः धर्मः वर्तते। तद्बोधकः अपि यत्र धातुः प्रयुक्तः वर्तते। परे इत्यनेन उपमानभूताः शत्रवः बोध्यन्ते। अतः उपमा पर इत्यनेन उपमेयभूताः अत्र शत्रवः बोध्यन्ते। तशत्रवः उपमेयाः सन्ति। निदाघ घर्मांशुः उपमानं वर्तते। दर्शन क्रिया कर्मत्वम् उभयोः अस्ति। अतः साधारण धर्मः वर्तते। उपमावाचकः यत्र शब्दः नास्ति। अत्र एवं प्रश्नः न कर्तव्यः यत् नमुल प्रत्ययः यः वर्तते स उपमाबोधकः भवेत्। तर्हि यत्र विचारः अस्ति नमुल प्रत्ययः यत्र भावे विहितः अस्ति। अतः तस्य इवार्थकता यत्र नमुलः न स्वीक्रियते। अतः वाचक लोपः अत्र अस्ति। पुनः अग्रे
उपमाने कर्मणि च वर्तते, तो कर्मणि उपपदे उपमान भूते धातोः नमुल भवति च इत्यनेन तत्र कर्तुः अपि ग्रहणं वर्तते। तर्हि कर्तरि उपमाने उपपदे सति धातोः नमुल भवति। एतस्य उदाहरणं दीयते उत्तरार्धे। स पुनः पार्थ संचारं संचरत्यवनीपतिः। स प्रसिद्धः वर्तते प्रस्तुतः अवनीपतिः, अवन्याः पृथिव्याः पतिः राजा। स संचरति, मृधे संचरति, सम्यक रूपेण चरणं करोति। तो संचारः तस्य कीदृशः वर्तते? पार्थ संचारम्। लौकिकः विग्रहः भविष्यति अवनीपतिः पार्थः इव संचरति। अत्र पार्थः इव, अत्र पार्थः इति पदम् उपमानवाचकम्। कर्तुः अवनीपतेः विशेषणं, तस्मात् तत्रापि प्रथमा कर्तृविशेषणत्वात् अयमपि कर्तृबोधकम् इदमपि कर्तृबोधकम्। तर्हि सम उपसर्गः चरधातोः यत्र पूर्ववदेव नमुल प्रत्ययः। तो अवनीपतिः पार्थ संचारं संचरति, अर्थात अवनीपतिः मृधे पार्थः इव संचरति। नमुल प्रकृति भूतः यत्र सम उपसर्ग पूर्वकः चर धातुः, अतः स एव अनुप्रयुक्तः वर्तते संचरति इत्यत्र। युद्धादिहि करणक पार्थ कर्तृक संचाराभिन्नः वर्तते। युद्धाधिकरणक राज कर्तृक संचारः इति यत्र बोधः भवति। पूर्वार्धे द्वयोः कर्मणोः उपमानोपमेय भावः। निदाघ घर्मांशोः उपमानस्य तमिति पदबोध्यस्य राज्ञः च कर्मणः। अत्र तु पार्थरूपः यः कर्ता, अवनीपतिः यः कर्ता, तयोः एव उपमानोपमेय भावः वर्तते। एवं अत्र कर्तृरूपे उपमाने उपपदे सति यः नमुल प्रत्ययः भवति तद्गता वाचक लुप्ता उदाहृता वर्तते। एवं वाचक लोपे सति अत्र याः षड्विधाः लुप्तोपमा भवन्ति ताः उदाहृताः। इदानीं यावत् एकस्यैव लोपः प्रदर्शितः, धर्मस्य लोपः, उपमानस्य लोपः एवं च वाचकस्य लोपः। अग्रे द्वयोः लोपं प्रतिपादयति कि क्वचित् द्वयोः लोपः भवति। तो एतद् द्विलोपे क्विप समासगा। एतत् शब्देन अत्र धर्मस्य वादेः वाचकस्य च परामर्शः ग्रहणं वर्तते। तर्हि एतयोः धर्मवाद्योः लोपे सति द्विलोप्ता अर्थात धर्मवाचक लुप्ता या भवति
लुप्तोपमा स्वाद्विधा भवति क्विप प्रत्यय गता एवं च समास प्रत्यय गता भवति द्वयोः लोपे सति क्विप प्रत्ययः अपि आचारार्थे विधीयते तत्र वार्तिकं वर्तते सर्वप्रातिपदिकेभ्यः क्विप वा वक्तव्यः उपमानवाचकं यत् प्रातिपदिकं तस्मात् प्रातिपदिकादेव न तु पदात् प्रातिपदिकादेव यत्र क्विप प्रत्ययः विधीयते तर्हि उदाहरणं दीयते सविता विधवति विधुरपि सवितरति तथा दिनन्ति यामिन्यः यामिनीयन्ति दिनानि च सुख दुःख वशीकृते मनसि सुखेन दुःखेन च वशीकृतं यदा मनः भवति अर्थात सुखाधीनं सुखयुक्तं यदा मनः भवति अथवा दुःखयुक्तं यदा मनः भवति तदा किं भवति सुखवशीकृते मनसि सविता विधवति सवित्री शब्दः सूर्यस्य बोधकः यः सविता भवति सूर्यः स विधुः इव आचरति तो विधुः इव चंद्रः इव आचरति इत्यर्थे विधु शब्दात् क्विप प्रत्ययः कर्तरी अयं कर्तृरूपात् उपमानात् तत्र वर्तते क्विप प्रत्ययः तो क्विप प्रत्ययस्य तु सर्वस्य लोपः एव भवति क्विप प्रत्ययः यः वर्तते स एकः दुर्जन सदृशः प्रत्ययः यः स्वयं न दृश्यते किंतु कस्यचित् गुणं वृद्धिं च बाधते तो क्विप प्रत्यय निभः कश्चित् गुण वृद्ध्योरभाजनम् इत्यादि उक्तं वर्तते क्विप प्रत्ययः यत्र भवति तत्र गुण वृद्धयः न भवन्ति अस्तु तब विधु इति धातुः जातः सनाद्यन्ता धातवः इत्यनेन विधु इत्यस्य धातु संज्ञा ततः लट्लकारः भवति सप् प्रत्ययः भवति तो विधु अति पुनः उकारस्य गुणः भवति सार्वधातुकार धातुकयो एवं विधवति इति रूपं भवति तर्हि अर्थः भवति सविता विधुरिव आचरति विधु कदा यदा सुखेन युक्तं मनः भवति सुखे सति सविता सूर्यः अपि विधुरिव प्रतीयते सूर्यस्य प्रतापः अपि सह्यः भवति एवं यदा दुःखेन वशीभूतं मनः भवति तदा विधुः अपि चन्द्रः अपि सवितरति सविता इव आचरति तो सवित्री शब्दात् तथैव प्रत्ययः सविता इव आचरति एवं यदा सुखेन वशीकृतं मनः भवति तदा यामिन्यः यामिनी शब्दस्य अर्थः रात्रिः तो यामिन्यः रात्रयः याः भवन्ति सा दिनन्ति दिन इव आचरन्ति रात्रिः अपि रात्रयः अपि दिनवत् प्रतीयन्ते अर्थात् अंधकारः अपि प्रकाशमयः प्रतीयते यदा सुखवशीकृतं मनः भवति किन्तु दुःखवशीकृते मनसि यामिनेयन्ति दिनानि दिनानि यानि सन्ति तानि यामिन्यः इव आचरन्ति रात्रिः इव आचरन्ति दुःखयुक्ते मनसि सति प्रकाशः अपि अंधकारः प्रतीयते तो दिनानि अपि प्रकाशयुक्तानि दिनानि अपि यामिनी इव आचरन्ति इति यामिनीयन्ति दिनानि यत्र उक्तम् अत्र सर्वत्र सविता वर्तते
उपमानम सविता वर्तते अत्र उपमेयः विधुः अस्ति उपमानम तर्हि सवित्री रूपस्य उपमेयस्य विधुरूपस्य उपमानस्य च यत्र कथनम् अस्ति। साधारण धर्मवाचकं पदम आचारार्थे यः विहितः वर्तते क्विप्रत्ययः असौ क्विप्रत्ययः स्वयं लुप्तः तस्य साधारण धर्मस्य अपि वाचकं पदम् अत्र नास्ति एवं उपमायाः अपि वाचकं पदं नास्ति। तथैव विधुः अपि सवितरति यत्र विधुः वर्तते उपमेयः सविता वर्तते उपमानं तद्वयोः एव अत्रापि वर्तते उपादानं। तथैव यामिन्यः दिनन्ति तो यामिन्यः यत्र उपमेयाः सन्ति दिनानि उपमानानि सन्ति तथैव अग्रे दिनानि यानि सन्ति तानि उपमेयानि सन्ति और यामिन्यः यानि सन्ति तानि उपमानानि सन्ति। अत्र उपमानोपमेययोः एव बोधकः शब्दः वर्तते अत्र अतः साधारण धर्मस्य लोपः वाचकस्य च लोपः वर्तते। तर्हि क्विप प्रत्ययगता या द्विलुप्ता भवति धर्मवाचक लुप्ता तस्या उदाहरणम् इह प्रत्तम्। अद्य कालः यातः पुनः सोमवासरे अस्मिन्नेव समये अद्य एतावदेवास्तु।